सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेन्दुरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोर्नुगं वीर्याणि प्रवोचय्यः पार्थिवानि विमनेर्जातं योऽस्तभाय दत्तरं सदस्तं विचक्रमाणस्त्रेतोरुगायो विष्णुरराटमसि विष्णोः पृष्ठमसि विष्णोऽस्म्यप्रे स्थो विष्णोऽस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे ॐ शान्ति शान्ति शान्तिः। यातवेदसे सुनवामसो ममरादीयतोरितः विवेकः सानपर्णदुर्गाणि विश्वामावेव सिन्धुं दुरितात्यग्निः कामग्निवर्णान्तमसा धर्मिणे वैरोचनीं कर्मफलेषु युक्तां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुलानबुद्धि भवातोकाय तनयाय संयोः विश्वाणि नो दुर्गः जातवेदस्नाभाद्दुर्दादिवर्षि अग्ने अत्रिवन्मनसा ज्ञानोऽस्माकं बोध्यैतातनूनां प्रदाचितं सकमानमग्निकुङ्गेन परमात्ततस्तात् दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः रत्नोषिकमेभ्यो स्वाञ्चाग्ने तनुं विप्रयस्वास्मभ्यं च सौभगमायजस्व नागस्य पृष्ठमपि संवसानो वैष्णवीनो वैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। हिरण्यवर्णां हरिणीं स्वर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां जातवेदो लक्ष्मीमानवगामिनी यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वान्नतप्रबोधिनी श्रियं देवीमुपक्वे श्रीर्मा देवी दुषदां तां स्वस्तिनां हिरण्यप्राकारामार्धां गृह्णन्तीं कृतां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वे श्रियं चन्द्रां प्रभासां श्रियं लोके देवजुष्टामुदारां तां पत्नीं चरणमहं प्रपद्ये। लक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। प्रातुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अबोधिमसमृद्धिं च सर्वाण्यन्नुत मे गृहात् तद्वारान्तरादर्शान् नित्यवृत्तान्तरीषिणी ईश्वरीकं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममापूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रेयसः कर्दमेन प्रजाभूतानि सम्भवकर्दमा श्रियं वासय मे गृहे मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतवसने गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां महावः जातवेदो लक्ष्मीमणवगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषं महादैव्यै च विद्महे विष्णुपत्नी च प्रचोदयात्।